दशकम् 88 सन्दानगोपालम् प्रागेवाचार्यपुत्रा कृधिनिशमनया स्वीयशत्सूनुवीक्षा काङ्क्षन्त्या माधुरुक्त्या सुदलभुवि बलिम् प्राप्यतेनार्पितं स्वं दादुःशाभार्दिरण्यान् विदगशिभुभवान् शौरिजान् कंसभग्नान् आलीयैदान् प्रदर्श्यान् सबदमदयताः पूर्वपुत्रान् मरीचे श्रुतदेव यदि श्रुतं द्विजेन्द्रं बहुलाशं नृपतिं च भक्तिपूर्णम् युगपत्वमनुग्रहेदुकामा मिथिलां प्रापिततापदैरमेदः गच्छन्ति मूर्तिरुभयो युगपन्निकेतम् एकेन भूरिविभवे विगिलोपचारः अन्येन तद्धिनभृतैश्च बलौदनाद्यैः तुल्यं प्रदेदित ददादज मुक्तिमाभ्याम् भूयोदद्वारवत्यां द्विजतनयमृतिं तत्सलाभानवीत्वम् को वा दैवं निरुन्द्यात् इति किल कथयन् विश्ववो दाप्यसोडा विष्णोगं विनेतुं त्वयिमनुजधिया कुण्डितां चास्य बुद्धिं तत्त्वारूढां विदातुं परमतमपद प्रेक्षणेनेति मन्ये नष्टास्तास्य पुत्राः पुनरवितवदुपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अदतदवसरे द्वारकामारपातः मैत्र्या दत्तोषितोऽसौ नवमसु दमृतौ यप्रवर्य प्ररोदम् श्रुत्वा चक्रे प्रतिज्ञामनुभगदसुतः सन्निवेक्षे कृशानुम् मानीसत्त्वमपृष्ट्वा द्विजनिलयगतो बाणजालिन्महास्त्रीरुन्धन सूरिगेयं पुनरभिसगता दृष्टनट्टे कुमारे यां यामेन्द्रिं ददान्या सुरवरनगरी विद्यया साध्यसन्तो मोघोद्योगपरीशन् कुतबुधि भवता सस्मितं वारिदो भूते सार्धं तेन प्रतीचिं दिशमदिज विना चन्दनेन वियादो लोकालोकं व्यनेरस्तिमिरभरमदो चक्रदाम्ना निरुन्धम् चक्रां सुकृष्टदृष्टिं सिदमदविजयं पश्य पश्येदिवारां पारे त्वं प्राददर्शः किमभिहितमसां दूरदूरं पतन्ते तत्रासीनं भुजङ्गादिवशयनतले दिव्यभूषायुधाद्यैः आवीतं पीरशेलं रतिनवदलदश्यामलं श्रीमदङ्गां
मूर्तीनामीशिदारम् परमिघतृणाम् एकमत्तम् श्रुतीनाम् स्वामेव त्वम् परात्मन् प्रियसगसगितो नेमिद क्षेमरूपम् युवामेव द्वावदिग विवृजान्तर्स्फितदया विभिन्नौ सन्द्रष्टुम् स्वयमहमहर्षम् द्विजसुतानेनयेदम् द्रागेतानिधि गलु वितीर्णाम् पुनरमुम् द्विजादायादा प्रणुदमहिमा पाण्डुजनुषा एवम् नानाविहारैः जगदभिरभयन् वृष्णिवंशम् प्रभूष्णन् नीजानो यज्ञवेदैः अतुलविकृतिभिः प्रीणयन्नेन नेत्राम् भूभरक्षेपदम्बत् पदकमलजुषाम् मोक्षणायावतीर्णः पूर्णम् ब्रह्मैव साक्षात् यदुषु मनुजता रूषितस्त्वम् बलासि प्रायेण द्वारवत्याम् अवृददयितदा नारदस्तद्धसाद्रः तस्माल्लेभे कदाचित् खलु सुहृदनिधिः त्वत्पिता सत्त्वबोधम् भक्तानाम् अग्रयायि स च खलु मतिमान् उद्धवस्तत्त्वयेव प्राप्तो विज्ञानसारम् सकिल जनहितायातुनास्ते बदल्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीतिः स्नेहद्वेषानुराग प्रभृतिभिरतुलैः अश्रमैः योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वगः सर्वलोकाः सत्वं विश्वाप्तिशान्त्यै पवनपुरपदे भक्तिपूर्त्यै च भूयाम् सत्वं विश्वाप्तिशान्त्यै पवनपुरपदे भक्तिपूर्त्यै च भूयाम् सत्वं विश्वाप्तिशान्त्यै पवनपुरपदे भक्तिपूर्त्यै च भूयाम् ॐ श्रीं सन्तानगोपालाय नमः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।